यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृता धर्मसंस्थापनाथाय युगे युगे जय वसुदे वसुतन्दे देवङ्कंशाडु तीव्रमर्दनम देवकी परमानंदं कृष्ण वंदे जगद्गुरु श्री कृष्ण वंदे जगद्गुरु ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ चतुर्थो ध्यायः श्रीभगवानुवाच इमो विवस्वते योगं प्रोक्तवा विवस्वान् विवस्वान्मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह योगो नष्टः परन्तप स एवायं मया तेद्ययोगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम् अर्जुन उवाच अपरम भवतो जन्म परं जन्म विवश्वतः कथमे तद्विजानीयां त्वमादौ प्रोक्तवानिति श्री भगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहो वेद सर्वाणि नत्वं वेथ अजोऽपि सन्नव्ययात्मा भूतानामीश्वपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृता धर्म संस्था संभवामी युगे युगे जन्म कर्म च मे वेति तत्वतः त्यक्त त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भदाम्यहं मम वर्तमान वर्तन्ते मनुष्याः सर्वशः काङ्क्षन्तः कर्मणां सिद्धि यजन्तः इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मा विध्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् किं कर्म किम कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु सयुक्तः कृष्णकर्मकृत् यश सर्वे समारं भा काम पंडितं बुधा त्वा कर्म फला संगन नित्य तृप्तो निराश्रयः कर्मण्यभिप्रवृत्तो पिनेव किञ्चित करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्व परिग्रह शारीर कर्म कुरोति किल विषम यदृच्छालाभ संतुष्टो तो समसिद्धावसिद्धौ च कृत्वापि गतसंगश्य मुक्तश्य ज्ञानावस्थित चेतस यज्ञायाचरत कर्म समग्रम प्रविलीयते ब्रह्मार्पण ब्रह्म हविर् ब्रह्माग्नौ हविर ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् देश यज्ञे योगि परुपासते ब्रह्माघ्ना वजे यजे नोपजुति श्रोत्र दीनींद्रिियान शब्दादीन जुहवती शब्दीन्षयान इंद्रििया जुहवती जु सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चा परे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो योगयज्ञास्तथा परे यत, यत स्वाध्यायज्ञानयज्ञास्तव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा परश्यत अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वे पेते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनं नायल्लोकोऽस्त्य यज्ञस्य कुतो नः कुरु सत्तम एवं बहुविधायज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयां द्रव्य मयं द्यज्ञाज्ञानय जफ़्फरं तपः सर्वं कर्मा खिलं पा तज्ञाने परिसमाप्यते तद्विद्धिप्रणिपाते न परिप्रस्ने न सेवया तु पदेख्यंति तेज्ञानं ज्ञानी न सत्त्वदर्शिनः या जात्वा न पुनर्मोहम एवया शशिपांडव ए न भूतान्य शेषेण त्रक्षस्यात्मन्यथो मई अपि छेदसिपापेभ सर्वेभ पपकृतमह सर्वं ज्ञानप्लवेनैव बृजिनं यथे धांसी समोस्म सात्कुतेर्जुन ज्ञावर्मा भस्म सात्ते तथा नि जश्रमिह विद्यते तस्वी योग कालनात्त्म नात्मनिविन्दति श्रद्धा वा लभते ज्ञानन्तत्परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परो न सुखं संशयात्मनः योग संन्यस्त कर्माण ज्ञान संखिन्न संशय आत्मवंत कर्मा निबध्नती धनंजय तस्माद्ञान संभूत पृष्ठ ज्यानात्म चित्न तत्सधिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यानकर्मसन्न्यासयोगो नाम चतुर्धोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दो वासुदेवं व्रजप्रियं धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुं जय श्रीकृष्ण ी गुरुचरण सरोजरज निजमनु मुकुरु सुधारी वरणौ रघुवर विमलजसु बुद्धिहीन तनु जानिके सुमिरौ पवन कुमार बलबुधि देहु मोहि हरहु कलेस विकार। जय हनुमान ज्यान गुन सागर जय कपि उजागर राम रामदूत अतुलित बलधामा अंजनी पुत्र पवन नामा महावीर विक्रम बजरंगी मति निवार सुमति के संगी कंचन बरन विराज सुबेसा कानन कुंडल पुंचित केसा हाथ वज्र ओध्वजा ध्वजा विराजे कांधे मूज जने साजे शंकर सुवन केसरी नंदन तेज प्रताप महाजगवन्दन विद्यावान कुनीयति चातुर राम काज को आतुर प्रभुचरित्र सुनिवेकोरसिया रामलखन सीतामनवसिया सूक्ष्मरूपधरि सियहि सी दिखावा लंक लङ्कजरावा रूप धरि असुर संहारे रामचंद्र के काज सवारे लायस जीवन लखन जियाए, जी श्री रघुबीर भर शिर लाये रघुपति भाई सहसुम रोजस गावे अस कहि श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिक् कभी को विद कह सके कमाते तुम उपकार सुग्री बही की ना राम मिलाय दीना तुमरो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली ही मधुर फल जानू प्रभु मुद्रिका मेली मुख मही जल दिलांगी गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे दे राम दुआरे तुम आज्ञा बिनु पैसारे सब सुखला है तुम्हारी सरना तुम तुम्हार रक्षक काहू को डरना आपन तेज संभारो आपे तीनों लोक हाँकते कांपे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुना रोग हरे सब पीरा जपत निरन्तर हनुमत वीरा संकट ते हनुमान छुडाव मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनो जो कोई लावे सोई अमित जीवन फल पावे चारों पर ताप तुम्हारा है पर सिद्ध साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को दुख विसरावे अंतकाल रघुबर वरपुर जाई जहाँ जनम हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल वीरा जय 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 हनुमान गोसाई कृपा करहु गुरुदेव नाई जो सद्वार पाठ कर कोई झूट हि बन्दि सुख हो जो यह पढ़े हनुमान चलीसा होय सिद्धि साखी गौरीसा तुलसीदास सदा की जय नाथ हृदय महडेरा पवन तनय संकट मंगल मूरति रूप राम लखन सीता सहित हृदय भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय